दुर्गासप्तशत्याः एकं व्याख्यानं विद्यते गुप्तवती इति। गुप्तवती इत्युक्ते भास्कररायः इति नाम्ना केचन आसन्। तैः कृता इयं व्याख्या। तत्र चण्डी विषये, चण्डी नाम का इति वदति। तत्र चण्डी नाम परब्रह्मणः पट्टमहिषी देवता। परब्रह्म विद्यते किल, परब्रह्म यदि पुरुषत्वेन स्वीक्रियते तर्हि तस्य पट्टमहिषी नाम राजा अस्ति। राज्ञः अनेकाः पत्न्यः भवेयुः। तासां पत्नीनां मध्ये या प्रधाना विद्यते सा पट्टमहिषी इति उच्यते। एवमेव परं ब्रह्म विद्यते। परं ब्रह्मणः प्रधानतया या शक्तिः विद्यते तस्याः शक्तेः किं नाम चण्डी इति नाम। तत्र चण्डी नाम परब्रह्मणः पट्टमहिषी सा देवता। तदनन्तरं किमर्थं चण्डी इति शब्दः प्रयुज्यते परब्रह्मणः पट्टमहिषी विषये, किमर्थं चण्डी शब्दः प्रयुज्यते इति चेत् तदर्थं वदति। लोके केचन प्रयोगाः सन्ति। चण्डभानुः, चण्डवादः, यदा तत्र सूर्यं प्रति चण्डभानुः इति वादप्रतिवादविषये वादविषये चण्डवादः इति एतादृशव्यवहारेषु चण्डशब्दः प्रयुज्यते। तत्र चण्डशब्दस्य कः अर्थः दृश्यते इत्युक्ते भानुः सूर्यः, सूर्यस्य शक्तिः तावत् एतावती एव शक्तिः, एतावान् एव प्रभावः इति परिच्छिद्य वक्तुं यदा न शक्यते तदानीं चण्डभानुः इति प्रयुज्यते। यदा वादः इयान् एव वादः, एतादृशः एव वादः, अस्मिन् सन्दर्भे वादः परिसमाप्तः इति परिच्छिद्य यदा वक्तुं न शक्यते, यत्र परिच्छेदः एव नास्ति वादे तत्र चण्डवादः इति शब्दः प्रयुज्यते। एवञ्च चण्डशब्दस्य कः अर्थः इति पृष्टे एतादृशप्रयोगद्वयं मनसि निधाय यदि पश्यामः, यत्र परिच्छेदः नास्ति तादृशपरिच्छेदरहितवस्तुविषये चण्डशब्दः प्रयुज्यते। चण्डभानुः चण्डवादः इत्यादौ इयत्ता अनवच्छिन्न इयत्ता इत्युक्ते इदं परिमाणम् अस्य इत्युक्ते यान्, तस्य भावः इयत्ता। एवञ्च एतादृशपरिमाणम्, एतावत् परिमाणम् इत्यर्थः, तदेव इयत्ता। इयत्ता अनवच्छिन्न, एतावता परिमाणेन अवच्छिन्नम् एतत् वस्तु। इदं तावत् 1 किलो विद्यते, 2 किलो विद्यते इति परिमाणेन अवच्छिन्नं स्यात् केचन पदार्थाः। तथा यः पदार्थः इयत्ता रूप परिमाणेन, इयत्ता इति शब्देन परिमाणसामान्यं गृह्यते। परिमाणसामान्यम् इत्युक्ते केनापि परिमाणेन अनवच्छिन्नं स्यात्। तादृशपदार्थपरः चण्डशब्दः। भानुः चण्डः इत्युक्ते भानोः शक्तिः तावत् एतावत् परिमाणपरिमितम् इति परिमिता इति वक्तुं न शक्यते इत्यर्थः। इयत्तानवच्छिन्न असाधारणगुण। एवञ्च इयत्ता अपरिच्छिन्नत्वं नाम कीदृशगुणः? असाधारणगुणः। सामान्यतया सर्वोऽपि पदार्थः इयत्ता अवच्छिन्नः एव स्यात्। एवञ्च इयत्तावच्छिन्नत्वेनैव सर्वेषां पदार्थानां साधारणगुणः
इयत्तानवच्छिन्नत्वं तावत् इयत्तया अनवच्छिन्नत्वं तावत् किम् असाधारणगुणः तादृश असाधारणगुणविशिष्टः यः स एव असाधारणगुणशाली इत्युच्यते असाधारणगुणशाली परत्वेन एवञ्च चण्डः इत्युक्ते असाधारणगुणशाली इत्यर्थः चण्डपदस्य प्रयोगदर्शनात् इति उक्तवान् तावदेव एवञ्च उदाहरणद्वयं प्रदर्शितवान् सर्वत्र एवमेव इति उक्त्वा उपरि गच्छति भवतु पुरिञ्जिगर्काः சொல்றான் एवञ्च यदि वयं कोशेषु पश्यामः चण्डशब्दस्य एवम् अर्थः विद्यते वा तथा एव सर्वे स्वीकुर्वन्ति वा इति चेत् द्रष्टव्यं प्रयोगदर्शनात् प्रयोगः अस्ति सः एकः हेतुः इतः परं यद् उच्यते तस्य अयं हेतुः एकः इयत्तायाश्च देशकालवस्तुकृतत्रैविध्येन इयत्ता इत्युक्ते तत्र इदं परिमाणम् अस्य इति यान् इयतः भावः इयत्ता एवञ्च इदं शब्दे इदं परिमाणम् अस्य इत्युक्ते अस्य इति परिमाणविशिष्टपदार्थः गृह्यते अस्य कस्यचित् पदार्थस्य परिमाणं यान् इदम् इति परिमाणसामान्यम् उच्यते एवञ्च किमपि परिमाणं यस्य तावत् किमपि परिमाणं विद्यते सः किमित्युच्यते यान् इति उच्यते एवं तस्य भावः इयत्ता इत्युक्ते परिमाणपरिमितस्य यः भावः सः किमित्युच्यते इयत्ता इयत्ता च त्रिभिः प्रकारैः भवति तत्र देशकृत इयत्ता कालकृत इयत्ता वस्तुकृत इयत्ता इति त्रैविध्यं भवति देशकृत इयत्ता इत्युक्ते अयं देशः 10 किलोमीटर् परिमितः इत्युक्ते 10 किलोमीटर् इति परिमाणेन परिमितः भवति सः देशः तत्र इयत्ता किं देशरूपपरिमाणपरिमितत्वमेव देशविशेषरूपपरिमाणपरिमितत्वमेव इयत्ता इत्युच्यते कालकृत इयत्ता का इति पृष्टे तत्र तस्य वयः 100 समाः इति वदति एवञ्च 100 समाः इति यः कालः स एव कालः तस्य पदार्थस्य किं विद्यते परिमाणं विद्यते एवञ्च कालरूपपरिमाणपरिमितत्वम् इयत्ता इति वस्तुकृत तत्र वस्तु आधारीकृत्य तत्र अनयोः देशयोः मध्ये अयं देशः अस्ति इति वदामः एवञ्च अनयोः इति इदानीं तावत् आन्ध्रदेशस्य तद्वत् कर्णाटकदेशस्य च मध्ये तमिळ्नाडुप्रदेशः इत्युक्ते ताभ्यां वस्तुभ्यां देशन् वाङ्गीक्रियाणि यद् भवतु अन्यत् किमपि स्वीक्रियताम् तत्र घटपटाभ्यां भिन्नः अन्यः कश्चन कोऽपि उच्यते मठः इति उच्यते एवञ्च तादृशवस्तुद्वयपरिच्छिन्नः भवति अथवा अन्यत् परिमाणं भवति तत्र द्रोणो व्रीहिः इति उच्यते तत्र द्रोणरूपं यत् परिमाणं तत् परिमितं भवति इत्येवं अन्यत् किमपि अस्ति अहं स्मृत्वा वदामि एवञ्च एवं वस्तुकृत इयत्ता देशकृत इयत्ता कालकृत इयत्ता इति तावत् इयत्ता तावत् त्रिविधा इयत्तायाश्च देशकालवस्तुकृतत्रैविध्येन तर्हि अत्र चण्डशब्दस्य कः अर्थः इयत्तानवच्छिन्नासाधारणगुणशाली इत्यर्थः तर्हि देशकृत इयत्तानवच्छिन्ना कालकृत इयत्तानवच्छिन्ना वस्तुकृत इयत्तानवच्छिन्ना या शक्तिः विद्यते परब्रह्मणः सा एव चण्डी
एवञ्च चण्डीशब्देन परब्रह्मणः या शक्तिः विद्यते सा च शक्तिः किं रूपा देशरूपपरिमाण अपरिच्छिन्ना कालरूपपरिमाणापरिच्छिन्ना वस्तुरूपपरिमाणापरिच्छिन्ना एव शक्तिः चण्डी इत्युच्यते एवञ्च चण्डी शब्दप्रयोगादेव परब्रह्मणः शक्तेः स्वरूपं ज्ञायते एतादृशविशिष्टत्वं यत्र तत् चण्डी एवञ्च परब्रह्म सा एव चण्डी इति यत्तायाश्च देशकालवस्तुकृतत्रैविध्येन तादृशपरिच्छेदत्रतयराहित्यस्य परब्रह्मैकलिङ्गत्वात् तादृशपरिच्छेदत्रतयराहित्यं कुत्र भवेत् इत्युक्ते परब्रह्मणि एव भवेत् परब्रह्मणः लिङ्गं परब्रह्मणः एव एकं लिङ्गं किं तत् लिङ्गं देशकालवस्तुरूप परिच्छेदत्रतय रहितत्वं कुत्र सम्भवति ब्रह्मणि एव सम्भवति परब्रह्मणि एव सम्भवति एवञ्च परब्रह्मणः तत् लिङ्गं तर्हि चण्डी यत्र विद्यते चण्डी तत्र एतादृशचण्डगुणः यत्र विद्यते तदेव परब्रह्म चण्डी एव यत्र लिङ्गं विद्यते तदानीं लिङ्गं दृष्ट्वा हेतुं दृष्ट्वा साध्यमनुमीयते किल तद्वत् यदि कस्मिंश्चित् पदार्थे चण्डी इति एतादृशशक्तिः स्यात् तर्हि स एव पदार्थः किमिति भवति परब्रह्म भवति अवगतं वा इदानीम् आरम्भे तावत् परब्रह्मणः पट्टमहिषी इति उक्तम् इदानीं तावत् तस्याः नाम किं चण्डी इति नाम विद्यते इति कृत्वा एतादृश चण्डशब्देन कः गृह्यते यत्ता अपरिच्छिन्नत्वं यत्र सा एव चण्डी इति उच्यते एवञ्च सा चण्डी तादृशं लिङ्गं यत्र विद्यते स एव किमित्युच्यते परं ब्रह्म किं कारणम् एतादृशं लिङ्गं तत्र एव सम्भवति यदि धूमः स्यात् तर्हि तत्र किं स्यात् साध्यं निरेव स्यात् तद्विति एतादृशं लिङ्गं चण्डत्वम् इति एतादृशं लिङ्गं यदि स्यात् तर्हि तत् किं भवितुमर्हति परब्रह्म एव भवितुमर्हति परब्रह्मैकलिङ्गत्वात् चण्डी नाम परब्रह्मणः पट्टमहिषी देवता इति वक्तव्यम् अवगतं वा चण्डी नाम परब्रह्मणः पट्टमहिषी देवता परब्रह्मैकलिङ्गत्वात् चण्डी नाम पर्वतः वह्निमान् पट्टमहिषी देवता परब्रह्मणः पट्टमहिषी देवता चण्डी नाम इति किं पक्षः परब्रह्मणः पट्टमहिषी देवता इति तावत् साध्यं तत्र हेतुः कः इत्युक्ते परब्रह्मैकलिङ्गत्वात् किं कस्य परब्रह्मैकलिङ्गत्वात् परिच्छेदत्रतयराहित्यस्य परब्रह्मैकलिङ्गत्वात् अवगतं वा एकः विषयः समाप्तः तदनन्तरं यद्यपि चडिकोपे इति धातोः निष्पत्तिः अन्यः वदति न चण्डकोपः चण्डभानुः चण्डवादः इति एते तावत् किं लौकिकप्रयोगाः तान् प्रयोगान् परमप्रमाणत्वेन आश्रित्य एवं अर्थवर्णनम् असाधु परन्तु धातुः कः इति विचार्यमाणे चडिकोपे इति धातुः एवञ्च चण्डः नाम यस्य कोपः विद्यते स एव चण्डः इति वक्तव्यः एवञ्च कोपरूपः एव अर्थः चण्डी इति शब्दस्य कथं त्वया एवं व्याख्यायते इति चेत् तदर्थं वदति यद्यपि चडिकोपे इति धातोः निष्पत्तिः अङ्गीकरोमि तस्मिन् पक्षेपि चण्डी नाम परब्रह्मणः पट्टमहिषी देवता इति वक्तुं शक्नोमि इति वदति कथं तदापि कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इत्यादिना प्रसादो निष्फलो यस्य कोपोऽपि च निरर्थकः न तं भर्तारमिच्छन्ति षण्डं पतिमिव स्त्रियः इत्यादिना च
महाभयजनकत्वेनैव कोपस्य साफल्योक्तेः तादृशे एव कोपे चडिधातोः मुख्यवृत्त्या प्रवृत्तेः तद्वशादेव नमस्ते रुद्रमन्यवे इत्यादिना प्रथमं मन्यवे एव नमस्कार दर्शनात् भीषास्माद्वातः प्रवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पंचमः इत्यादि श्रुत्या वायुवादिभयजनककोपस्यापि परब्रह्मलिङ्गत्वम् अक्षतमेव। अस्मिन् पक्षेपि तत्र इदानीं किमुच्यते त्वया चण्डी इत्युक्ते यत्र कोपः विद्यते यस्यां शक्तौ कोपः विद्यते सा एव शक्तिः चण्डी इति वक्तव्या। एवञ्च सा चण्डी कुत्र परब्रह्मणः पट्टमहिषी इति वक्तुं न शक्यते। कोपः सर्वत्र भवितुमर्हति। त्वया किम् इदानीं किं साध्यते? चण्डी नाम का इति पृष्टे चण्डी नाम परब्रह्मणः पट्टमहिषी देवता। अवगतं वा? அப்ப இது மாத்திக்கோடா, சாத்தியம் மாத்திக்கலாம். ஆமா, चण्डी पक्षः भवतु। चण्डी का नाम चण्डी? पर्वतः। कीदृशः पर्वतः इति पृष्टे वन्यमान् इतिवत् चण्डी। का नाम चण्डी इति पृष्टे परब्रह्मणः पट्टमहिषी देवता। तदेव उचितम्. அப்படிதான் அவரே ஆரம்பிச்சார். நான் தான் தப்பா சொல்றேனா? நானும் அப்படிதான் சொன்னானா? இல்ல சார், பட்டமகிஷி தேவதா ஹேத்து வந்து பரமகிஷி. அப்ப चण्डी நாம, அப்ப चण्डी அப்படின்றது வந்து पक्षः। चण्डी तत्र चण्ड्यां किं साध्यते? परब्रह्मणः पट्टमहिषीत्वं साध्यते। परब्रह्मणः पट्टमहिषीत्वं साध्यते। हेतुः कः அப்படின்னு கேட்டா, चण्ड शब्दस्य कुत्र शक्तिः? देश काल वस्तु रूप परिच्छेद तृतीय राहित्यात्। परिच्छेद तृतीय राहित्य रूप परब्रह्मैक लिंगात्। ಅದು ಹೇತು. ಪರಬ್ರಹ್ಮಲಿಂಗಮಿದೆ ಏತಾದೃಶ ಪರಿಚ್ಛೇದ ತೃತೀಯ ರಾಹಿತ್ಯ ರೂಪ ಪರಬ್ರಹ್ಮೈಕ ಲಿಂಗಾತ್. परब्रह्मलिंगात् चण्डिका परब्रह्मणः पट्टमहिषी एवं साधितं। तदनन्तरं किं न चण्डी इति शब्दस्य त्वया कः अर्थः स्वीकृतः? परिच्छेदतृतीयरहिता अथवा परिच्छेदतृतीयरहितत्वम् इत्यर्थे स्वीकृते एव किं सिद्ध्यति? परब्रह्मणः पट्टमहिषीत्वं सिद्ध्यति। किं कारणं? परिच्छेदतृतीयराहित्यं कस्य लिङ्गं? ब्रह्मणः। परब्रह्मणैकलिङ्गम् इति कारणात्। परन्तु इदानीं वदामि, चडिशब्दस्य तावत् चण्डकोपः इति प्रयोगाः तावत् विरलाः एव। चडी धातुः तावत् कोपार्थकः तथा एव किल निष्पन्नः। तस्मिन् पक्षे तावत् परिच्छेदतृतीयराहित्यम् इत्यर्थः न सम्भवति। एवञ्च परिच्छेदतृतीयराहित्यम् इति अर्थे स्वीकृते एव चण्डी नाम परब्रह्मणः पट्टमहिषी इति साधयितुं शक्नुमः। चण्डी शब्दः तत्र चडी धातुः तावत् कोपार्थकः इति स्वीकृते परब्रह्मणः पट्टमहिषीत्वं तावत् चण्ड्यां न सिद्ध्यति किल। चण्डी परब्रह्मणः पट्टमहिषी इति वक्तुं न शक्नुमः किल। तर्हि किं तत्र किं वा उत्तरं, किं समाधानम् इति पृष्टे वदति, ननु अस्मिन्नपि पक्षे चडिकोपे इति चडी कोपार्थकचडिधातोः एव चण्डीशब्दः निष्पन्नः इति पक्षे अपि चण्डी किं भवति? परब्रह्मणः पट्टमहिषी देवता इति वक्तुं शक्नुमः। किं कारणं? सोऽपि कोपः परब्रह्मैकलिङ्गम्। यथा वा तत्र देशकालवस्तुरूपपरिच्छेदराहित्यं परब्रह्मणः लिङ्गं, तथा कोपोऽपि परब्रह्मणः लिङ्गमेव।
यदि कोपः विद्यते चण्डी नाम कोपविशिष्टा इत्यर्थे अपि कोपविशिष्टत्वं कस्य भवति इति पृष्टे परब्रह्मणः एव भवति। कोपः कुत्र भवेत्? परब्रह्मणि एव भवेत्। कोपः अस्ति वा? तर्हि कुत्र कोपः अस्ति? चण्ड्यां कोपः अस्ति। कोपः अस्ति वा? तर्हि सा चण्डी परब्रह्मणः पट्टमहिषी एव। किं कारणं? कोपः कुत्र सम्भवति? परब्रह्मणि एव सम्भवति इति वक्तुं शक्नुमः इति वदति। कोपः सर्वस्यापि भवति, सर्वस्यापि मनुष्यस्य भवति। असाधारणगुणः इति तत्र एवञ्च कोपः साधारणगुणः एव किल। परब्रह्मणः कोपः असाधारणगुणः इति कथं वा वक्तुं शक्यते इति पृष्टे वदति। प्रियव्याख्याता भास्कर रायर् அப்பைய दीक्षितरे எல்லாம் பார்த்தா தூக்கி விளையாடுவா, ஜாலியாக விளையாடுவா அவண்டே. सः वदति ननु कोपः सर्वस्यापि जीवस्य आत्मनः भवति, नरस्य भवति, तत्र जन्तोः अपि भवति। परन्तु कोपः इति कः ग्राह्यः कोपशब्देन इति पृष्टे यः कोपः व्यर्थः न भवति, यः कोपः सफलः भवति, स एव कोपः कोपत्वेन ग्राह्यः। यः कोपः निष्फलः भवति, येन कोपेन किमपि प्रयोजनं न भवति, तर्हि सः कोपः कोपत्वेन न ग्राह्यः। अवगतं वा? तर्हि कस्य कोपः सफलः भवति इत्युक्ते ईश्वरस्य कोपः एव सफलः भवति। अस्माकं कोपाः प्रायः निष्फलाः भवन्ति। प्रायः इति उच्यते चेत् सर्वदा कस्य कोपः सफलः इत्युक्ते ईश्वरस्य कोपः, परब्रह्मणः कोपः एव सफलः भवति। एवञ्च कोपः यत्र कोपः विद्यते तत् किं भवितुमर्हति? परब्रह्म एव भवितुमर्हति। अवगतं वा? किम् एवम् उच्यते इत्युक्ते कोपम् अधिकृत्य बहु वदति। कोपः नाम इति कोपम् अधिकृत्य बहु वदति। किमिति वदति सः? प्रसादो निष्फलो यस्य कस्य सः वदति तदापि कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे। जातरोषस्य कस्य देवाश्च बिभ्यति संयुगे। रोषः नाम कोपः। यस्य कोपः जातः तं दृष्ट्वा संयुगे युद्धे के देवाः बिभ्यति। कस्य बिभ्यति? देवा जातरोषस्य कस्य देवाश्च बिभ्यति। बिभेति बिभ्यतः बिभ्यति, देवाश्च बिभ्यति इति एका श्रुतिः। तेन किं ज्ञायते? यदि कोपः अस्ति तर्हि देवाः तावत् बिभ्यति इति ज्ञायते। तर्हि देवानां भयोत्पादकः कः? कोपः। यदि कोपः देवानां भयोत्पादकः स्यात् तदानीमेव सः कोपः सफलः। तदनन्तरं प्रसादो निष्फलो यस्य कोपोऽपि च निरर्थकः न तं भर्तारमिच्छन्ति षण्डं पतिमिव स्त्रियः। षण्डं पतिं नपुंसकं पतिं स्त्रियः यथा न इच्छन्ति तद्वत् भर्ता नाम पतिः यस्य पत्युः प्रसादः निष्फलः भवति, कश्चन पतिः तावत् प्रसीदति, तस्य प्रसादेन फलं न भवति, सः कुप्यति, कोपेनापि फलं न भवति, प्रसादोपि निष्फलः, कोपोपि निष्फलः, तर्हि तादृशभर्ता यः नेता विद्यते सः व्यर्थः। तत्र पतिं प्रियमिव स्त्रियः, तादृशं नेतारं जनाः नेच्छन्ति। एवञ्च एतेन च किं ज्ञायते? कोपः तावत् सफलः स्यात् इति ज्ञायते। इत्यादिना किं ज्ञायते? महाभयजनकत्वेनैव कोपस्य साफल्योक्तेः। कोपः कथं स्यात्? महाभयजनकः स्यात्। महाभयजनकः यदि स्यात् तदानीं स एव कोपः सफलः। कोपस्य साफल्योक्तेः
तादृशे एव कोपे चडिधातोः मुख्यवृत्त्या मुख्यवृत्तिः तत्र तर्हि चडिकोपे इत्युक्ते अस्मादृशानां कोपः प्रायः व्यर्थः भवति, परन्तु परब्रह्मणः कोपः एव सदा सार्थकः भवति। तत्र किं प्रमाणं? कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे इति उक्तत्वात् ब्रह्मणः कोपेन एव संयुगे देवाः बिभ्यति इति उक्तत्वात् चडि इत्युक्ते कोपार्थकः चड् धातुः। तत्र कीदृशकोपार्थकः? सफलकोपार्थकः एव चड् धातुः स्वीकर्तव्यः। सफलकोपः कुत्र विद्यते? ब्रह्मणि एव विद्यते। एवञ्च चण्डी इत्युक्ते सफलकोपविशिष्टा। सफलकोपविशिष्टा यथा वा इतः पूर्वं परिच्छेदत्रयराहित्यं कुत्र परब्रह्मणः एव लिङ्गम् इत्युक्तं, तद्वत् सफलकोपः कस्य लिङ्गं? परब्रह्मणः एव लिङ्गम्। एवञ्च चण्डी इत्युक्ते सफलकोपविशिष्टा देवता परब्रह्ममहिषी। कस्मात् कारणात्? सफलकोपवत्वात् तथा वक्तव्यम्। चडिधातोः मुख्यवृत्त्या प्रवृत्तेः तद्वशादेव इत्युक्ते यः कोपः महाभयजनकः विद्यते तादृश महाभयभीताः ये सन्ति देवाः ते एव देवाः इतः परं यद्यदुच्यते तत्सर्वं कुर्वन्ति। किं कुर्वन्ति? नमस्ते रुद्रमन्यवे इत्यादिना प्रथमं मन्यवे एव नमस्कारदर्शनात्। नमस्ते रुद्रमन्यवे, हे रुद्र तव मन्यवे तव कोपाय नमः इति वेदः वदति। किमर्थं? कोपं स्तौति, कोपं नमस्करोति। किमर्थं? स एव कोपः महाभयजनकः। ईश्वरस्य कोपः, कोपात् भयं जातं, भीतिः जाता। भीतभीताः तावत् देवाः किं कुर्वन्ति? नमस्कुर्वन्ति। तद्वशादेव इत्युक्ते किं? महाभयजनकत्वादेव नमस्ते रुद्रमन्यवे इत्यादिना प्रथमं मन्यवे एव नमस्कारदर्शनात्। अन्या श्रुतिः किं का विद्यते? भीषास्मात् वातः पवते। वातः वायुः किं करोति? वायुः वाति, पवते। वायुः तावत् वाति। किमर्थं वाति? तूष्णीं तावत् तत्र शेतुं शक्नोति किल? शेते वासः न, सदा वाति। किमर्थं? भयं। कस्मात्? अस्मात्। कस्मात् इत्युक्ते ब्रह्मणः भयात्। तर्हि अस्मात् भीषात् इत्युक्ते अस्मात् भयं। भयं कदा भवति इत्युक्ते तस्मिन् कोपः विद्यते। अस्मात् इत्युक्ते यत्र कोपः विद्यते तस्मात् या भीतिः विद्यते तस्मात् तस्याः वातः पवते। भीषास्मात् वातः पवते। भीषा उदेति सूर्यः प्रतिदिनम् उदेति। किमर्थं? विलम्बेन आगच्छतु अथवा मम लीव् इति एकस्मिन् दिने नागच्छति वा न। किं कारणं? भीतिः। तर्हि भयजनकः कः? कोपः। कोपः कुत्र विद्यते? ब्रह्मणि विद्यते। भीषास्मादग्निश्चेन्द्रश्च, अग्निः च इन्द्रश्च अस्मात् भीषात् स्वस्वकार्यं कुरुतः। मृत्युर्धावति पञ्चम इति। मृत्युः धावति, मृत्युः अपि स्वकीयकार्यं करोति। धावित्वा कार्यं करोति। एतत् सर्वम् इत्यादि श्रुत्या वायुवादिभयजनककोपस्यापि परब्रह्मलिङ्गत्वम् अक्षतमेव। तर्हि वायुवादिभयजनककोपः, कोपः कस्य लिङ्गं? ब्रह्मणः लिङ्गं। तर्हि चण्डी इत्युक्ते सफलकोपविशिष्टा इत्युक्ते सफलकोपः अस्ति वा? तर्हि परब्रह्मणः शक्तिः एव। किं सफलकोपः कस्य गुणः? परब्रह्मणः गुणः।
तर्हि तादृशपरब्रह्मणः शक्तिः विद्यते किल, सापि कथं स्यात्, सा एव कथं स्यात्, सफलकोपविशिष्टा स्यात्। तर्हि चण्डी सफलकोपविशिष्टा इत्युक्ते ब्रह्मणः परब्रह्मणः पट्टमीषि इति ज्ञातम्। इत्यादि श्रुत्या वायुवादिभयजनककोपस्यापि परब्रह्मलिङ्गत्वम् अक्षतमेव। तर्हि परब्रह्मलिङ्गं किं, प्रथमं तावत् परिच्छेदत्रते राहित्यमिति एकं परब्रह्मलिङ्गं, तदनन्तरं महासफल महाभयजनक कोपविशिष्टत्वं परब्रह्मलिङ्गम्। अत एव महद्भयं वज्रमुद्यतम् इति श्रुतौ वज्रपदेन ब्रह्मैव उच्यते, नायुधविशेषः भयजनकत्वलिङ्गात् इत्युक्तम् उत्तरमीमांसायां कम्पनात् इत्यधिकरणे। उत्तरमीमांसा नाम वेदान्तः, वेदान्तग्रन्थे कम्पनात् इत्येकम् अधिकरणं विद्यते। तत्र कः विचारः, महद्भयं वज्रमुद्यतम् इति विद्यते। एका श्रुतिः, महत् भयं वज्रम् उद्यतं, वज्रं तावत् इदानीम् उत्पन्नं विद्यते। कीदृशं वज्रं, महद्भयं महाभयजनकं वज्रायुधम् उत्पन्नम् इति विद्यते। तत्र किं वज्रायुधं दृष्ट्वा सर्वस्यापि महद्भयं भवति न, किं कारणं, देवानां भयं न भवति किल। किञ्च इन्द्रः विद्यते, अथवा वज्रापेक्षया बलवान् कश्चन विद्यते, सः वज्रं दृष्ट्वा उद्यतम् उत्पन्नं वज्रं दृष्ट्वा सः न बिभेति, सः न बिभ्यात्। तर्हि महाभयं महद्भयं वज्रम् उद्यतम् इति वज्रशब्देन वज्रायुधं कथं वा गृहीतुं शक्यते इति विचिन्त्य, न महद्भयम् इत्युक्ते महाभय, कीदृशं भयं, सफलं महद्भयं यं दृष्ट्वा भवति, यस्य कोपेन भवति, स एव वज्रशब्देन ग्राह्यः। वज्रं दृष्ट्वा सर्वस्यापि महाभयं न भवति, कं दृष्ट्वा, ईश्वरं दृष्ट्वा भवति। एवं तद् अत्र वज्रशब्देन कः ग्राह्यः, ईश्वरः परब्रह्म एव ग्राह्यम् इति निर्णयः तत्र कृतः। तेन किं ज्ञायते, तत्र कोपः नाम सफलकोपः, यः कोपः भीतिमुत्पाद्य तद्वारा सफलः भवति, स एव कोपः कोपत्वेन ग्राह्यः। अन्ये सर्वेपि कोपाः कोपत्वेन न ग्राह्याः। कोपशब्दस्य मुख्यार्थः स एव, स च मुख्यार्थः कुत्र विद्यते, ईश्वरे एव विद्यते। एवञ्च चण्डी इत्युक्ते मुख्यकोपवती इत्युक्ते ईश्वरे एव सः गुणः विद्यते इति कारणात् तादृशगुणविशिष्टा शक्तिः इति सिद्ध्यति। लोके तावत् गौणकोपः एव सत्यम्। अस्माभिः कोपशब्देन अस्माकं कोपः इति अस्माभिः यः पदार्थः गृह्यते सः सर्वोऽपि किं गौणः एव। तत्र शिष्टानां तावत् यद्यपि कोपेन साफल्यं वर्तते, परन्तु महाभयजनकत्वं तत्र नास्ति, तथा वक्तुं शक्यते। तथा वक्तुं शक्यते। शिष्टानां यदि कोपः तर्हि तत्र साफल्यं किञ्चित् भवति किल। सत्यं सत्यं, परन्तु तत्र महाभयजनकत्वं नास्ति। महाभयजननद्वारा साफल्यं नास्ति। अतः कोपः, कोपात् महाभयोत्पत्तिः, महाभयात् साफल्यं। महद्भयं वज्रमुद्यतमिति श्रुतो वज्रपदेन ब्रह्मैव उच्यते, न आयुधविशेषः। किं भयजनकत्वलिङ्गात्, भयजनकत्वं महद्भयजनकत्वं कस्य विद्यते, परब्रह्मणः, परब्रह्मणि विद्यमानकोपे एव महद्भयजनकत्वं विद्यते इत्युक्तम् उत्तरमीमांसायां कम्पनादित्यधिकरणे। तस्मात् शब्दात् पुंयोगलक्षणे ङीषि। एवञ्च इदानीम् एवं वक्तव्यं, चण्डः इति शब्दस्य परब्रह्म इत्यर्थः। चण्डस्य स्त्री चण्डी इति। अवगतं वा? चण्डः इत्युक्ते कोपविशिष्टः, कोपविशिष्टस्य पत्नी चण्डी। कथं, कः प्रत्ययः, ङीष् प्रत्ययः। किं सूत्रं, पुंयोगादाख्यायाम्। तस्मात् शब्दात् इत्युक्ते चण्डशब्दात् पुंयोगलक्षणे ङीषि चण्डी इति पदनिष्पत्तिः। तत्स्वरूपं चोक्तं रत्नत्रयपरीक्षायां दीक्षितैः। अप्पय्यदीक्षितानाम् एकः ग्रन्थः रत्नत्रयपरीक्षा इति। तत्र दीक्षिताः एवं वदति, तत्स्वरूपं चण्ड्याः स्वरूपम् अथवा
परब्रह्मशक्तेः स्वरूपं नित्यं निर्दोषगन्धं निरतिशयसुखं ब्रह्मचैतन्यम् एकं धर्मो धर्मीति भेदद्वितयम् इति पृथग्भूय मायावशेन धर्मस्तत्रानुभूतिः सकलविषयिणी सर्वकार्यानुकूला शक्तिः च इच्छादिरूपा भवति गुणगणश्च आश्रयस्तु एक एव। अस्मिन् श्लोके चण्डी इति न परब्रह्मणः शक्तिस्वरूपं निरूपितं। तत्र किम् उक्तं? तत्र धर्मः धर्मी इति द्वितयम् अस्माभिः ग्राह्यम्। इदानीं प्रकृते कोपः इति गुणः धर्मः, सः कोपः यस्मिन् विद्यते सः धर्मी। एवञ्च कोपः इति उपलक्षणत्वेन गृहीतं, न केवलं कोपः, एतत् सदृशाः अन्ये बहवः गुणाः, एते सर्वेपि गुणाः धर्मः इति उच्यन्ते। अस्य एतेषां सर्वेषामपि गुणानां यः आश्रयः सः धर्मी इति उच्यते। अवगतं वा? एवञ्च वस्तुतः मिलित्वा उभयं मिलित्वा धर्मः धर्मी इति एतदुभयं मेलयित्वा यदि पश्यामः तर्हि तद्वस्तु कथं व्यवहर्तव्यं? तद्वस्तु इत्युक्ते नित्यं, तद् वस्तु नित्यं। वस्तु इत्युक्ते धर्मः धर्मी इत्येतदुभयं मेलयित्वा वदामः। नित्यं निर्दोषगन्धं, गन्धः नाम लेशः, निर्दोषगन्धं, दोषस्य गन्धः अपि तत्र नास्ति। दोषगन्धः नाम ईषत् तत्र किञ्चित् दोषः, किञ्चिदपि दोषः नास्ति। निर्गतः दोषगन्धात् इति निर्दोषगन्धं। निरतिशयसुखं, तत्र निरतिशयसुखं विद्यते, तत्र सुखं विद्यते। निरतिशयसुखं नाम तत्र अत्र यत् सुखम् अस्माभिः मनुष्यैः प्राप्यते तदपेक्षया निरतिशयसुखम् इत्युक्ते तदपेक्षया अतिशयजनकं सुखं किमपि नास्ति इत्यर्थः। निरतिशयसुखं ब्रह्मचैतन्यं, तत् ब्रह्म चैतन्यम् इति उच्यते। एकमेव तत्। तत् किं भवति? धर्मो धर्मीति भेदद्वितयम्। अवगतं वा? एवञ्च एकं ब्रह्म चैतन्यं निरतिशयसुखं निर्दोषगन्धं नित्यम् इति एकं विद्यते। तदेव किं भवति? पृथक् भवति। धर्मः, तत्र विद्यमानधर्मं मनसि निधाय केचन व्यवहाराः, एतेषां धर्माणाम् आश्रयः इति मनसि निधाय केचन व्यवहाराः। धर्मो धर्मीति भेदद्वितयम् इति पृथग्भूय मायावशेन। वस्तुतः तत्र पृथग्भावः कदापि न भवति। इदानीं वह्निः विद्यते, वह्नेरुष्णत्ववत् शक्तिः इति शैवागमेषु विद्यते। एवञ्च वह्नौ उष्णत्वं विद्यते। तत्र वह्निः इत्युक्ते उष्णत्वं तस्य आश्रयः इत्येतदुभयं मेलयित्वा एव मिलित्वा एव किं भवति? वह्निः इति उच्यते। परन्तु तत्र अस्माभिः ज्ञायते तत्र उष्णत्वम् इति एकः गुणः, तस्य गुणस्य आश्रयः कश्चन गुणी विद्यते, धर्मः विद्यते, धर्मी विद्यते इति वयं जानीमः। परन्तु कदापि उष्णत्वम् आश्रयं त्यक्त्वा बहिः न गच्छति। कदापि धर्मी स्वधर्मम् उष्णत्वं त्यक्त्वा बहिः न गच्छति। परन्तु मायावशेन मायावशेन तद् द्वितयमिति लोके व्यवह्रियते। धर्मो धर्मीति भेदद्वितयम्, भेदद्वितयमिति पृथग्भूय मायावशेन इति इत्येवम् इत्येवं। कथमित्येवं वदतु? धर्मो धर्मी इति मायावशेन पृथग्भूय भेदद्वितयं भवति। द्वौ भेदौ स्तः। धर्मः धर्मी, धर्मः एव शक्तिः इति शक्त्युपासकाः वदन्ति। धर्मी शिवः। एवञ्च धर्मः एव प्रधानः, शक्तिः एव प्रधाना इति शाक्ताः वदन्ति। धर्मी एव प्रधानः नाम शिवः एव। गुणस्य प्राधान्यं तेषां, गुणिनः आश्रयस्य प्राधान्यं शैवानां तदेव।
धर्मस्तत्रानुभूतिः धर्मः तत्र कथं विद्यते सकलविषयिणी सर्वकार्यानुकूला शक्तिः इच्छादिरूपा भवति तत्र अनुभूतिः नाम अनुभवः तत्र अनुभवः सकलविषयिणी तत्र सकलविषयिणी शक्तिः इति शब्दः विद्यते किल सः शब्दः स्त्रीलिङ्गः इति कृत्वा अन्येपि शब्दाः स्त्रीलिङ्गाः भवन्ति एवं च धर्मः एव किमित्युच्यते अनुभूतिः धर्मः एव शक्तिः एवं च धर्मशब्दं त्यक्त्वा शक्तिशब्दं स्वीकुरु शक्तिः कथं विद्यते सकलविषयिणी तादृशधर्मस्य एव सर्वेपि विषयाः भवन्ति लोके ये विषयाः सन्ति ते सर्वेपि विषयाः केन सम्बद्धाः धर्मेण सम्बद्धाः इत्युक्ते लोके घटः विद्यते पटः विद्यते एतत् सर्वं केन सम्बद्धं शक्त्या सम्बद्धं विद्यते धर्मेण सम्बद्धं विद्यते इप्पडी ஒரு மதம் புரிஞ்சுக்கணும் सकल विषयिणी शक्तिः सर्वकार्य अनुकूला भवति शक्तिः च इच्छादिरूपा इदानीं तावत् इच्छाशक्तिः इत्युक्ते इच्छायाः इच्छायां सर्वोऽपि पदार्थः विषयः भवति एवं च इच्छा कथं भवति सकलविषयिणी इच्छा तस्य शब्दस्य तत्र अन्वयः अस्माकम् इच्छा कथं विद्यते इत्युक्ते किञ्चित् विषयिणी तत्र कांश्चन पदार्थानेव न वयं किम् इच्छामः लोके विद्यमानान् सर्वान् पदार्थान् न वयं ज्ञातुमेव न प्रभवामः अतः ज्ञानशक्तिः कथं भवति सापि सकलविषयिणी भवति क्रियाशक्तिः इच्छाशक्तिः कथं भवति सापि सकलविषयिणी भवति कस्याः परब्रह्मणः या शक्तिः इच्छारूपा या शक्तिः सा सकलविषयिणी ज्ञानरूपा या शक्तिः ज्ञानरूपा नाम ज्ञानशक्तिः ज्ञानरूपा नाम या शक्तिः सापि सकलविषयिणी भवति क्रियारूपा या शक्तिः सा सर्वकार्यानुकूला भवति सा तावती क्रियाशक्तिः सर्वकार्य अनुकूला भवति धर्मस्तत्रानुभूतिः सकलविषयिणी तदनन्तरम् अनुभूतिः विद्यते किल इच्छा तावत् अनुभूतिरूपा विद्यते ज्ञानशक्तिः तावत् सकलविषयिणी भवति क्रियाशक्तिः सर्वकार्यानुकूला यथाक्रममन्वयः इच्छा नाम इच्छति नाम अनुभवः एव किल अस्माकम् इच्छापि कश्चन अनुभवः एव किल अस्माकम् इच्छायां के विषयाः भवन्ति इत्युक्ते केचन एव पदार्थाः ईश्वरस्य इच्छायां सर्वोऽपि विषयः भवति एवं च धर्मः शक्तिः धर्मः कः शक्तिः सा च शक्तिः प्रथमम् इच्छारूपा कथं इच्छारूपा शक्तिः कथं विद्यते अनुभूति तत्र सकल अनुभूतिरूपा भवति ज्ञानरूपा शक्तिः कथं भवति सकलविषयिणी भवति क्रियारूपा शक्तिः कथं भवति सर्वकार्यानुकूला भवति गुणगणश्च इयं शक्तिः सकलगुणगणरूपा भवति न केवलम् ईश्वरस्य त्रयः एव तिस्रः एव शक्तयः इच्छा ज्ञानं या इति न एवं अनेके गुणाः भवेयुः सकलगुणगणः अवगतं वा भवति गुणगणः सर्वोऽपि गुणगणः धर्मः सर्वोऽपि गुणगणः शक्तिः इत्युक्ते अन्ये गुणाः सन्ति वा आम् अलुप्तशक्तिमत्वम् अनन्तशक्तिमत्वम् अनादिबोधः इति षड्गुण्यपरिपूरितः इति वदामः षड्गुणाः अष्टौ गुणाः इति वदामः दशगुणाः इति वदामः ईश्वरस्य सकलकल्याणगुणसम्पन्नः इत्युक्ते निरवधिकगुणाः सन्ति एवं च सर्वोऽपि गुणगणः किमिति उच्यते शक्तिः इति उच्यते सर्वोऽपि गुणगणः एव धर्मः सर्वोऽपि गुणगणः एव शक्तिः
अस्य सर्वस्यापि इत्युक्ते सर्वस्यापि गुणगणस्य सर्वस्यापि धर्मगणस्य सर्वस्याः अपि शक्तेः यः आश्रयः विद्यते सः आश्रयः एकः एव। इच्छारूपस्य गुणस्य आश्रयः अन्यः, अवगतं वा? ज्ञानरूपस्य गुणस्य आश्रयः अन्यः इति न। पश्यतु, शक्तिश्चेच्छादिरूपा भवति गुणगणश्चाश्रयस्त्वेक एव। आश्रयः शिवः एकस्य एव शिवस्य शक्तयः अनेकाः भवन्ति। तत्स्वरूपम् इत्युक्ते परब्रह्मशक्तिस्वरूपं च उक्तं रत्नत्रयपरीक्षायां दीक्षितैः नित्यं निर्दोषगन्धं निरतिशयसुखं ब्रह्मचैतन्यमेकं धर्मो धर्मीति भेदद्वितयमिति पृथग्भूय मायावशेन धर्मस्तत्रानुभूतिः सकलविषयिणी सर्वकार्यानुकूला शक्तिश्चेच्छादिरूपा भवति गुणगणश्चाश्रयस्त्वेक एव। कर्तृत्वं तत्र धर्मी कलयति जगतां पञ्चसृष्ट्यादिकृत्ये धर्मः पुंरूपमाद्या सकलजगदुपादानभावं विभर्ति स्त्रीरूपं प्राप्य दिव्यं भवति च महिषी स्वाश्रयस्यादिकर्तुः प्रोक्ते धर्मप्रभेदादपि निगमविदां धर्मिवित् ब्रह्मकोटि इति एकमेवं ब्रह्म अनादिसिद्धया मायया धर्मी धर्मश्च इति द्विविधमभूत्। श्लोकस्य व्याख्यां करोति। एकमेव ब्रह्म, ब्रह्म किम्? एकमेव, स एव आश्रयः, सः धर्मो धर्मी धर्मः इति द्विविधम् अभूत्। एकं ब्रह्म द्विविधम् अभूत्। किमर्थम् एतत्? वह्निः इत्युक्ते एकः एव किल? कदाचित् वह्नेः शक्तिः पृथक् भवति, वह्निः आश्रयः धर्मी पृथक् भवति इति न भवति किल? परन्तु ब्रह्मविषये तावत् धर्मः पृथक् भवति, धर्मी पृथक् भवति। कथम् एतत्? एतत् सर्वं केन भवति इत्युक्ते मायावशेन भवति। मायया एवं भवत्येव। एतत् तावत् अनिवार्यमेव। किमर्थम्? इयं माया कदा उत्पन्ना? इयं माया अनादिमाया। एकमेव ब्रह्म अनादिसिद्धया मायया। एवञ्च माया, इदानीम् अस्मिन् दर्शने मायाशब्दः अन्यः, शैवसिद्धान्ते मायाशब्दस्य अर्थः अन्यः। इदं तावत् माया इति अज्ञानम् उच्यते। अज्ञानात् ब्रह्म अनादिसिद्धया मायया धर्मी धर्मश्चेति द्विविधम् अभूत्। सृष्ट्यारम्भे यत् प्राथमिकमीक्षणं तदैक्षत बहुस्यां प्रजायेय इति सोकामयत तत्तपोकुरुत इत्यादि त्रिविधश्रुतिसिद्धं ज्ञानेच्छाक्रिया समष्ट्यात्मकत्वं स एव ब्रह्मधर्मः स च धर्म्यभिन्नः एव स्वाभाविकी ज्ञानबलक्रिया च इति श्रुतेः तस्यैव धर्मत्वात् शक्तिरिति संज्ञा। इदानीं सर्वं वदति, पूर्वमेव अस्माभिः उक्तं, तस्य सर्वस्यापि व्याख्यां करोति श्रुतिप्रमाणम् आधारीकृत्य। सृष्ट्यारम्भे यत् प्राथमिकम् ईक्षणं, सृष्टि तत्र सृष्टेः पूर्वं ब्रह्मणः परब्रह्मणः स्थितिः अन्यथा भवति। सृष्टि आरम्भे, सृष्ट्यारम्भः नाम कः इत्युक्ते ब्रह्म तावत् किमपि न करोति, लोकसृष्टिः न जाता, तदानीं ब्रह्मणः अवस्था तावत् अन्या, स्वरूपम् अन्यत्। तदानीम् एतादृशभेदाः न भवन्ति, धर्मः धर्मी इति एतादृशभेदाः न भवन्ति। तादृशभेदरहितत्वेन काचन अवस्था सृष्टेः प्राक्। सृष्टिकाले किं भवति? सृष्ट्यारम्भे यत् प्राथमिकम् ईक्षणम् इत्युक्ते ब्रह्मणि कश्चन स्पन्दः भवति, किञ्चित् ओ इतः परं लोकसर्जनं करिष्यामि, लोकं सृजामि इति किञ्चित् प्राथमिकम् ईक्षणं, तदेव ईक्षणम् इति उच्यते। ब्रह्म पश्यति इत्युक्ते वस्तुतः चक्षुरादि इन्द्रियेण इन्द्रियार्थसंयोगः, इन्द्रियार्थसन्निकर्षः इति तत्सर्वं न।
ईक्षते इत्युक्ते चिन्तयति इत्यर्थः। प्राथमिकम् ईक्षणं विद्यते इति कुत्र विद्यते? वेदे विद्यते ईक्षणं। तदैक्षत तत् ब्रह्म ऐक्षत अपश्यत् न इति आलोचनां कृतवत् अकरोत्। किं? बहुस्यां प्रजायेय। तत्र बहु प्रजाः अहं करोमि इत्युक्ते सृष्टिं करोमि इति वेदः वदति किल। तर्हि प्रथमम् ईक्षणं विद्यते किल, तदेव किं तदेव किम् इत्युक्ते ज्ञानशक्तिः इति उच्यते। ज्ञानम् ईक्षणं। सोकामयत इति एका श्रुतिः। सः ऐच्छत् अकामयत इत्युक्ते लोकसृष्टिं कर्तुम् इच्छामि इति। तदेव इच्छाशक्तिः। अवगतं वा? तदनन्तरं तत् तपो कुरुत, तपः अकरोति इति, तदेव क्रियाशक्तिः। एवञ्च ब्रह्म यदा लोकसर्जनं कर्तुं तावत् पश्यति तदानीं तस्मिन् ब्रह्मणि या शक्तिः दर्शनशक्तिः सा एव ज्ञानशक्तिः। तदनन्तरं सोकामयत इति प्रजाः अहं करोमि इति यदा इच्छा स्यात् तदानीं का शक्तिः? इच्छाशक्तिः। एवञ्च वस्तुतः यदि इच्छा इति काचन शक्तिः ब्रह्मणि नाङ्गीक्रियते तर्हि तत् ब्रह्म न इच्छति किल। एवञ्च पूर्वमेव तस्मिन् ब्रह्मणि इच्छा इति कश्चन गुणः विद्यते, धर्मः विद्यते। क्रिया तत्तपो कुरुत, सतपो तप्यत इत्यादि विद्यते। एवञ्च तपः अकरोत् इत्युक्ते तत्र क्रिया इति काचन शक्तिः विद्यते। यदि शक्तिः न स्यात् तर्हि एतत् कर्तुं न शक्नोति। तत् तपो कुरुत इत्यादि त्रिविधश्रुतिसिद्धं किं? ज्ञानेच्छा क्रिया। अत्र पश्यतु, शैवसिद्धान्ते इच्छाज्ञानक्रिया इति क्रमः। अत्र तावत् ज्ञानेच्छा क्रिया इति। तत्र ज्ञानं ब्रह्मणि ज्ञानरूपगुणः धर्मः विद्यते इत्यत्र किं प्रमाणं? तदैक्षत बहुस्यां प्रजायेय इति। इच्छारूपगुणः धर्मः विद्यते इत्यत्र सोकामयत। क्रियारूपधर्मः गुणः विद्यते इत्यत्र तत् तपो कुरुत। एवञ्च इत्यादि त्रिविधश्रुतिसिद्धं। श्रुत्या किं सिद्ध्यति? एतत् तृतीयं तस्मिन् ब्रह्मणि पूर्वमेव विद्यते इति। मायावशेन यदि तत् तृतीयं क्रमात् बहिः कार्यं करोति तदानीमेव लोकसृष्टिः भवति। तदानीं किमिति? शक्तिः अन्या, ब्रह्म अन्यत् इत्येवं लोकव्यवहारः भवति। ज्ञानेच्छाक्रिया समष्ट्यात्मकत्वं स एव ब्रह्मधर्मः। ब्रह्मधर्मः कः? समष्ट्यात्मकत्वं। ज्ञानेच्छाक्रिया समष्ट्यात्मकत्वं ब्रह्मधर्मः। स च धर्मः समष्टिरूपः धर्मः। समष्टिरूपधर्मः नाम एतासां एतासां तिसॄणाम् अपि शक्तीनां समूहः समष्टिः। तदेव किमित्युच्यते? ब्रह्मधर्मः इत्युच्यते। स च ब्रह्मधर्मः धर्मी अभिन्नः एव। धर्मी अपेक्षया सः धर्मः अभिन्नः एव। तर्हि धर्मः धर्मी इति भेदबुद्धिः मायावशादेव भवति। मायां यदि त्यजामः तर्हि धर्मः धर्मी इति तयोर्मध्ये भेदः नास्ति इति वक्तुं शक्नुमः। भवतु इदानीं तव माया गता वा? नास्ति। इदानीमपि माया वशे एव अस्ति किल भवान्? आम्। तर्हि इदानीं कथं वा धर्म तयोः मध्ये भेदः नास्ति इति कथं वदसि इत्युक्ते शब्दप्रमाणम् आधारीकृत्य। किं वा शब्दप्रमाणं? स्वाभाविकी ज्ञानबलक्रिया च। ज्ञानबलक्रिया, ज्ञानं बलशब्देन इच्छा क्रिया, एतत् तृतीयं तस्य स्वाभाविकी, तस्य स्वभावः
स्वभावः इत्युक्ते धर्मिणः स्वभावः कदापि पृथक् न भवति। पूर्वं किमुक्तं? स च धर्म्यभिन्नः एव ब्रह्मधर्मः इति श्रुतेः तस्यैव धर्मत्वात् शक्तिः इति संज्ञा। एवञ्च एकमेव ब्रह्म तत्र धर्मित्वम् इति एकम् अंशम् आदाय यदि पश्यामः तर्हि सः शिवः इत्युच्यते। तस्मिन्नेव ब्रह्मणि धर्मत्वम् इति एतत् धर्मत्वावच्छिन्नत्वेन तदेव ब्रह्म शक्तिः इति उच्यते। धर्मित्वावच्छिन्नत्वेन तदेव ब्रह्म शिवः इत्युच्यते। अभेदस्वीकारात् इल्लडा ब्रह्म तावत् ब्रह्म इति यत् उच्यते तत्तावत् तत्र धर्मधर्मिभेदः नास्ति। ब्रह्मशब्देन यत् उच्यते तत्र धर्मधर्मिभेदः नास्ति। परन्तु तत्र विद्यमानधर्मं विद्यते किल, धर्मत्वम् आदाय धर्मत्वावच्छिन्नत्वेन यदि ब्रह्म पश्यामः तदानीं तदेव ब्रह्मशक्तिः इत्युच्यते। धर्मित्वावच्छिन्नत्वेन रूपेण यदि तदेव ब्रह्म स्वीक्रियते आद्रियते तदानीं तदेव ब्रह्म शिवः ईश्वरः इत्युच्यते। अवगतं वा? अत एव अथातो धर्मजिज्ञासा इति कौलोपनिषत् प्रथमसूत्रे जैमिनितन्त्रस्थ प्रथमसूत्रे इव न धर्मशब्दः चोदनालक्षणार्थजडवस्तुपरः अपितु ब्रह्मधर्मरूपचिच्छक्तिपरः एव। तेन तत्र धर्मपदम् अपनीय ब्रह्मपदप्रक्षेपस्त्वविदुषामेवेति समर्थितं तद्भाष्ये अस्माभिः। इदानीं यथा वा अथातो ब्रह्मजिज्ञासा इति मीमांसायाः प्रथमं सूत्रं, पूर्वमीमांसायाः। अथातो ब्रह्मजिज्ञासा इति उत्तरमीमांसायाः प्रथमं सूत्रम्। एवम् अन्यदपि सूत्रं विद्यते, अन्यापि उपनिषद् विद्यते। किमिति? कौलोपनिषत् इति विद्यते। किं तत्? कौलोपनिषत्। कौलं नाम कुलधर्मः। शाक्तपरम्परायां कौलपरम्परा इति एका परम्परा। तस्यां परम्परायां या उपनिषद् अङ्गीकृता विद्यते सा कौलोपनिषत्। तस्यां कौलोपनिषदि प्रथमं सूत्रं विद्यते अथातो धर्मजिज्ञासा इति। यथा वा पूर्वमीमांसायाम् अथातो धर्मजिज्ञासा तद्वदेव सूत्रम् अथातो धर्मजिज्ञासा इति विद्यते। अवगतं वा? अस्य सूत्रस्य व्याख्याकरणवेलायां कश्चन धर्मशब्दविषये कस्यचित् भ्रमः जातः। कश्चन किं चिन्तितवान् व्याख्याकारः, इदं तावत् कौलोपनिषद् विद्यते। उपनिषत् इत्युक्ते तत्र ब्रह्मविचारः एव किल स्यात्। धर्मविचारः पूर्वमीमांसा एव स्यात्। कौलोपनिषत् उत्तरमीमांसा शाक्तानां कौलानां कृते। तत्र अथातो धर्मजिज्ञासा इति भ्रमात् केनापि लिखितम् इति विचिन्त्य तत्र धर्मशब्दम् अपनीय सः स्वेच्छया अथातो ब्रह्मजिज्ञासा इति लिखितवान्। तं प्रति अयं ग्रन्थकारः भास्कररायः वदति, मूर्ख, पूर्वमीमांसायां धर्मशब्दः जडवस्तुपरः। जडवस्तु नाम किम् इत्युक्ते तत्र वेदबोधित इष्टसाधनताकः धर्मः। तत्र धर्मः इति कः उच्यते इत्युक्ते यागः उच्यते। यागः कीदृशः? जडपदार्थः। एवञ्च पूर्वमीमांसायां धर्मशब्देन जडपदार्थः निर्दिष्टः। परन्तु अत्र कौलोपनिषत् प्रथमसूत्रे धर्मशब्दः जडवस्तुपरः नास्ति, जडक्रियावस्तुपरः नास्ति। परन्तु इदानीं मया उक्तं किल, एकमेव ब्रह्म धर्मत्वावच्छिन्नत्वेन यदा गृह्यते तदानीं तदेव ब्रह्म शक्तिः इति उच्यते किल। एवञ्च अत्र धर्मशब्देन धर्मत्वावच्छिन्न ब्रह्म नाम शक्तिः उच्यते। एवञ्च अथातो ब्रह्मजिज्ञासा इत्यस्य अथातो शक्तिजिज्ञासा इत्यर्थः।
इत्येवं मया तत्र व्याख्यानं कृतं केनचित् मूर्खेण अन्यथा व्याख्यानं कृतं तत्तावत् त्यक्तव्यम् अत एव इत्युक्ते इतः पूर्वं शक्तिः नाम का इति पृष्टे धर्मत्वावच्छिन्नत्वेन धर्मत्वावच्छिन्नत्वेन यदा ब्रह्म गृह्यते धर्मत्वावच्छिन्नं यत् ब्रह्म तदेव शक्तिः इति अङ्गीकारादेव अथातो धर्मजिज्ञासा इति कौलोपनिषत् प्रथमसूत्रे किं कृतं मया जैमिनितन्त्रस्थ प्रथमसूत्रे इव जैमिनिशास्त्रस्थ प्रथमसूत्रे इव न धर्मशब्दः चोदनालक्षणार्थ जडवस्तुपरः जडवस्तु नाम किं तत्र यागादिः स च यागादिः कीदृशः चोदनालक्षणार्थः चोदनया एव प्राप्यते चोदना नाम वेदविधिः वेदेन यदा विधीयते यः विधीयते स एव धर्मः स च किं रूपः जडवस्तुरूपः चोदनालक्षणार्थः जडवस्तुपरः तत्र धर्मशब्दः तथा न अपि तु ब्रह्म धर्मरूपचिच्छक्तिपरः एव अवगतं वा ब्रह्म धर्मरूपचिच्छक्तिपरः एव तेन तत्र धर्मपदम् अपनीय ब्रह्मपदप्रक्षेपस्तु अविदुषामेव केचन अविद्वांसः एव धर्मपदम् अपनीय ब्रह्मपदं प्रक्षिप्तवन्तः इति समर्थितं तद्भाष्ये अस्माभिः इति वदति अस्यैव धर्मस्य अन्याः अपि संज्ञाः कथयता नागानन्दसूत्रेण धर्मस्वरूपमेव विशिष्य विवृतम् इदानीं एतावता मया किम् उक्तं धर्मः एव शक्तिः इति उक्तम् अस्यैव धर्मस्य इत्युक्ते ब्रह्मणः यः धर्मः विद्यते एकमेव वस्तु धर्मशब्देनापि उच्यते तदेव वस्तु शक्तिशब्देनापि उच्यते तदेव वस्तु गुणशब्देन अपि उच्यते अस्यैव धर्मस्य ब्रह्मणः गुणस्य अन्याः अपि संज्ञाः भवन्ति कथयता ताः संज्ञाः कथयन् अस्ति कथयत् अस्ति किं कथयति नागानन्दसूत्रम् इति एकं सूत्रं नपुंसकलिङ्गम् इति कृत्वा कथयत् इति मया उक्तं कथयता नागानन्दसूत्रेण नागानन्दसूत्रं तथा कथयति तत्र किम् उक्तं धर्मस्वरूपमेव विशिष्य विवृतम् अस्मिन् सूत्रे शक्तिमधिकृत्य किमपि न उक्तं धर्मस्वरूपमेव अधिकृत्य इत्युक्ते धर्मः एव शक्तिः भवति अवगतं वा पाल्कोवा विद्यते तस्य मूल्यं किम् इति पृष्टे इदानीं तस्य मूलं किमस्ति क्षीरं विद्यते क्षीरस्य इदानीं किं मूल्यम् इत्येव किल विविच्यते क्षीरमेव पाल्कोवा भवति किमिति एष एव विमर्शश्चितिः चैतन्यम् आत्मा स्वरसोदिता परावाचः स्वातन्त्र्यं परमात्मौन्मुख्यम् ऐश्वर्ये सत्तत्वं स्फुरता सारः मातृका मालिनी हृदयमूर्तिः स्वसंवित् स्पन्दः इत्यादि शब्दैः आगमैः उद्घोष्यते एष एव विमर्शः इत्युक्ते ब्रह्म विद्यते किल परब्रह्म तस्य यः धर्मः विद्यते सः विमर्शः इति उच्यते अवगतं वा तस्य किं नाम प्रकाशः विमर्शः इति ताभ्यां शब्दाभ्यां व्यवह्रियते तस्मिन् शास्त्रे प्रकाशः विमर्शः नाम धर्मः प्रकाशः इति धर्मी उच्यते एवं तत्र एष एव विमर्शः किमित्युच्यते चितिः इति उच्यते चैतन्यम् इति उच्यते आत्मा इति उच्यते स्वरसोदिता इति उच्यते परावाचः इति उच्यते स्वातन्त्र्यं परमात्मौन्मुख्यम् इति उच्यते ऐश्वर्ये इति वा सत् इति उच्यते तत्त्वम् इति उच्यते स्फुरता सारः इति उच्यते मातृका इत्युच्यते मालिनी इत्युच्यते हृदयमूर्तिः इत्युच्यते स्वसंविति इत्युच्यते स्पन्दः स्पन्दशास्त्रमिति तस्य नाम स्पन्दकारिकाः इति अस्ति तत् सर्वं एतत् काश्मीरशैवे एवं व्यवहारः
इत्यादि शब्दैः आगमैः उद्घोष्यते इति तत्तत् प्रवृत्तिनिमित्तानि तद्भाष्ये एव विवृतानि किं भोः प्रवृत्तिनिमित्तं किम् एतेषाम्? इदानीं तत्र परब्रह्मणः गुणः एव धर्मः इति उच्यते स एव धर्मः विमर्शः किमर्थं धर्ममुद्दिश्य विमर्शशब्दः प्रयुज्यते तर्हि एकस्मिन् एव धर्मे यदि प्रवृत्तिनिमित्तम् अन्यत् विद्यते तदानीं तत् प्रवृत्तिनिमित्तम् आधारीकृत्य विमर्शः उच्यते एकमेव क्षीरं विद्यते तत्र विद्यमानं प्रवृत्तिनिमित्तं यदा अन्यथा भवति तदानीं तदेव क्षीरं किमिति उच्यते काफी इति उच्यते तदेव क्षीरं कदाचित् टी इति उच्यते तत्र विद्यमानप्रवृत्तिनिमित्तं अथवा फलं विद्यते आम्रफलम् इति वदामः तत्र यदि अम्लगुणः अधिकः तदानीम् आम्रम् इति तत्र किं तत्र केशाः इति न तद् त्वचः यदि बहवः भवेयुः तदानीं चूतफलम् इति वदामः एवं तत्र भेदः विद्यते आम्रफलं चूतफलम् अन्यत् किं नाम रसालः यदि अत्यधिकरसः स्यात् तदानीं रसालम् इति नाम तस्य एवञ्च एकमेव फलं प्रवृत्तिनिमित्तभेदात् अन्यथा शब्दाः भवन्ति यागाङ्गत्वेन यदि पयः क्रियते तर्हि सान्नायं भवतु तथा भवतु एवञ्च एकस्य एव धर्मः एवं भिन्नभिन्नव्यवहाराः कथं सम्भवन्ति इत्युक्ते प्रवृत्तिनिमित्तभेदात् कानि तानि प्रवृत्तिनिमित्तानि इत्युक्ते इदानीं मया न उच्यते तदेव ग्रन्थं पश्य तत्तत् प्रवृत्तिनिमित्तानि तद्भाष्ये एव विवृतानि स एव धर्मः महाविष्णुभवानी इति भेदेन द्विविधो भूत्वा जगतः सृष्टिस्थिति लयतिरोधानानुग्रहात्मक कृत्यपञ्चककर्ता अभूत् इदानीं ब्रह्मणि तावत् मायावशेन धर्मी धर्मः इति भेदद्वितयं धर्मः तावत् अनेकधा उच्यते इति उक्तं किल स एव धर्मः यदा पुरुषत्वं स्वीकरोति तदानीं स एव धर्मः महाविष्णुः इति उच्यते स एव धर्मः यदा स्त्रीत्वविशिष्टः भवति तदानीं स एव धर्मः शक्तिः इत्युच्यते अवगतं वा स एव धर्मः महाविष्णुभवानी भेदेन महाविष्णुः नाम पुमान् भवानी नाम स्त्री भेदेन द्विविधो भूत्वा धर्मः द्विविधो भूत्वा जगतः किं करोति जगतः सृष्टिं करोति जगतः स्थितिं करोति जगतः अथवा जगतः सृष्टिं कुरुतः जगतः स्थितिं कुरुतः जगतः लयं कुरुतः जगतः तिरोधानं कुरुतः जगतः अनुग्रहं कुरुतः एतत् सृष्टिस्थिति लय तिरोधानानुग्रहात्मक कृत्यपञ्चकं कुरुतः पञ्चकृत्यानि कुरुतः अतः एते कृत्यपञ्चककर्तारौ एतौ धर्मत्वावच्छिन्नौ तदेव धर्मित्वावच्छिन्नस्तु ईश्वरः इति उच्यते शिवः धर्मित्वावच्छिन्नं ब्रह्म शिवः धर्मत्वावच्छिन्नं ब्रह्म विद्यते किल तदेव ब्रह्म पुनः अपि पुंस्त्वावच्छिन्नः यदा भवति तदा महाविष्णुः इति स्त्रीत्वावच्छिन्नः यदा तदानीं भवानी इति एतदेव रत्नत्रयपरीक्षा इत्यत्र एतदेव विवृतम् अपेदीक्षितैः तदेव येभिः इत्युक्ते एते भास्करराय विद्वांसः तैः अपि किं स्वीक्रियते द्विविधो भूत्वा कर्ता अभूत् जपाकुसुमस्यैव रञ्जनकर्तृत्वेऽपि रागाश्रयत्वेन मात्रा स्फटिकस्यैव शुद्धस्यापि धर्मिणः सान्निध्यमात्रेण कर्तृत्वव्यवहारः इदानीं रञ्जनकर्तृत्वेऽपि रागाश्रयत्वेन मात्रा स्फटिकस्यैव शुद्धस्यापि धर्मिणः सान्निध्यमात्रेण कर्तृत्वव्यवहारः इदानीम् अन्यः विषयः इदानीं भवतु जगत्कर्ता कः जगत् सृष्टिकर्ता कः जगत् स्थितिकर्ता कः जगल्लयकर्ता कः
जगत्तिरोधानकर्ता कः जगदनुग्रहकर्ता कः इति पृष्टे किं महाविष्णुः एतस्य सर्वस्यापि कर्ता इति वक्तव्यम् अथवा शक्तिः भवानी एव कर्ता इति वक्तव्यम् इत्युक्ते तदुभयमेव भवति। तर्हि धर्मी विद्यते किल सः तावत् एतत् कर्ता इति कदापि न भवति किल। तर्हि शिवस्य जगत्कर्तृत्वं न सिद्ध्यति किल कदापि इति चेत् वदति पश्यतु स्फटिकं विद्यते तस्य समीपे जपाकुसुमम् एकं निक्षिप्यते जपाकुसुमे एव रक्तवर्णः विद्यते जपाकुसुमं किं करोति स्वनिष्ठरक्तवर्णेन स्फटिके तावत् रागं रक्तवर्णम् उत्पादयति न उत्पादयति तत् प्रतीतिं जनयति। इदानीं तत्र रागकर्तृत्वं कुत्र विद्यते इत्युक्ते पुष्पे एव विद्यते। वस्तुतः रागकर्तृत्वं कस्य पुष्पे एव रागकर्तृत्वं विद्यते स्फटिके रागकर्तृत्वं न सम्भवति किल। तद्वति शिवे जगत्कर्तृत्वं न सम्भवति किल इति पृष्टे तदानीं वदति पश्यतु प्रकृते जपाकुसुमं स्वनिष्ठरक्तवर्णद्वारा स्फटिके रागं प्रदर्शयति प्रकाशयति जनयति प्रतीतिं जनयति। अतः इदानीं जपाकुसुममेव किं रञ्जनकर्ता रञ्जनकर्तृ इति वयं वदामः। परन्तु यदि स्फटिकमेव सर्वथा नास्ति तदानीं रक्तवर्णं रञ्जनकर्तृत्वम् अस्मिन् सम्भवति वा? तर्हि स्वसान्निध्यमात्रेण स्फटिकं किं करोति तत्र समीपे तिष्ठति स्फटिकस्थितिम् आधारीकृत्य एव तस्मिन् स्फटिके रक्तवर्णप्रतीतिं जनयति जपाकुसुमम्। एवञ्च स्वसान्निध्यमात्रेण कर्तृत्वं तत्रापि अङ्गीकर्तव्यम्। स्फटिकं किं वदेत् यदि अहं न भवेयं तर्हि रञ्जकत्वं त्वयि न सम्भवति। एवञ्च त्वयि इत्युक्ते पुष्पे अहं रञ्जनकर्तृ इति पुष्पं कदा वक्तुं शक्नोति? स्फटिकम् इति एकं वस्तु स्यात् तदानीमेव तस्मिन् स्फटिके एव तत्र रागम् उत्पादयेत् रागप्रतीतिम् उत्पादयेत्। अवगतं वा? एवञ्च स्फटिकं किं वदेत् रञ्जनकर्तृत्वं यदि त्वयि सम्भवेत् तर्हि मम सान्निध्यं स्यात् इति सान्निध्यं माध्यमेन स्फटिकमपि रञ्जनकर्तृ भवितुमर्हति। तद्वदेव प्रकृते यदि धर्मी नास्ति तर्हि यदि प्रकृते धर्मस्य एव प्रपञ्चकर्तृत्वम् इति अस्माभिः उक्तं तथापि यदि धर्मी नास्ति तर्हि अस्य धर्मस्य आश्रयः एव न भवेत् इति एवञ्च आश्रयं विना आश्रयी नास्ति गुणिनं विना गुणी नास्ति धर्मिणं विना धर्मी नास्ति इति कारणात् धर्मस्य धर्मसत्तां प्रति धर्मी कारणम् इति कृत्वा तदपि किं भवति कर्ता भवति तस्मिन्नपि कर्तृत्वं सम्भवत्येव। पुष्पे रक्तवर्णः एतत् पश्यतु जपाकुसुमस्य एव रञ्जनकर्तृत्वे अपि रञ्जनकर्तृत्वं कुत्र विद्यते जपाकुसुमे एव विद्यते। तथापि रागाश्रयत्वेन मात्रा त्वया यः रागः रागविषयकप्रतीतिः त्वया या उत्पन्ना सा प्रतीतिः कुत्र भवति? स्फटिके एव भवति। रागाश्रयत्वं कुत्र? स्फटिके एव। रागाश्रयत्वेन मात्रा केवलं रागाश्रयत्वम् आधारीकृत्य स्फटिकस्यैव शुद्धस्यापि धर्मिणः स्फटिकं कथं विद्यते? शुद्धं विद्यते। तत्र अस्य रागस्य लेपः न भवति। तद्वत् शुद्धस्यापि धर्मिणः शुद्धः धर्मी कः? ईश्वरः। ईश्वरः स्वसान्निध्यमात्रेण कर्ता भवति। ईश्वरे स्वसान्निध्यमात्रेण ईश्वरे कर्तृत्वव्यवहारः अक्षतः एव। ईश्वरः कर्ता इति कथने दोषः नास्ति इत्यर्थः। तद्गतो धर्मोऽपि न जडः न जीवः अपि तु चितिस्वतन्त्रा विश्वसिद्धिहेतुः इत्यादि शक्तिसूत्रोक्तस्वरूपं ब्रह्मैवेत्युपनिषत्सिद्धान्तः इति श्लोकद्वयस्य पिण्डितः निश्चोदितः अर्थः। तस्य श्लोकद्वयस्य अप्पय्यदीक्षितैः रचितस्य श्लोकद्वयस्य अयम् अर्थः।
तद्गतः धर्मोऽपि पश्यतु लोके इदानीं धर्मी एव चित्त्वेन व्यवह्रियते धर्मिनिष्ठः यः धर्मः सः चित्त्वेन न व्यवह्रियते इदानीं पश्यतु यस्य बुद्धिः विद्यते सः बुद्धिमान् चेतनः इत्युच्यते परन्तु बुद्धिः तावत् अचेतना बुद्धिमान् एव चेतनः एवं च बुद्धिः जडः तादृशबुद्धिविशिष्टः चेतनः धर्मी एव चेतनः तद्वत् प्रकृते अपि कश्चन किं वक्तुम् आरभते सर्वत्र धर्मी चेतनः धर्मः तावत् अचेतनः किल अचेतनः धर्मः कथं वा द्विधा भूत्वा जगत्कर्तृत्वादिकं यतः जडः किमपि कर्तुं न शक्नोति किल कथम् एतत् इति पृच्छति तदानीं वदति लोके तावत् धर्मः जडः भवितुमर्हति गुणः प्रकृते तावत् ब्रह्मणि यः धर्मः सः धर्मः तदपि सोऽपि धर्मः चित्येव चेतनः एव किं प्रमाणं तदर्थं तत्र सूत्रादिकं प्रमाणत्वेन प्रदर्शयति तद्गतो धर्मोऽपि न जडः अवगतं वा ओ जडः नास्ति वा तर्हि जीवाः एवञ्च जीवाः एवं कश्चन सिद्धान्तः ब्रह्म विद्यते ब्रह्मणः धर्मः कः इत्युक्ते अन्ये जीवाः एव धर्माः गुणिनः शेषभावः इत्येवं वदति कश्चन सिद्धान्तः एवञ्च धर्मशब्देन यः पदार्थः उच्यते सः जीवः एव एवञ्च जीवविशिष्टः एव धर्मी यदि जीवः तावत् किञ्चिज्ञः सर्वज्ञः नास्ति यदि जीवः एव धर्मः तर्हि जीवस्य किञ्चिज्ञत्वात् तत्र सर्वज्ञकार्यं जगत्प्रति कर्तृत्वं तस्य न सम्भवति इति सः वदति अतः न जीवः धर्मः न जीवः अपि तु सः कः चितिः धर्मः अपि चितिः स्वतन्त्र विश्वसिद्धिहेतुः एवञ्च लोके तावत् धर्मिणं त्यक्त्वा धर्मः स्वतन्त्रतया न व्यवहरति धर्मी एव व्यवहरति तत्र धर्मः तिष्ठति तावदेव परन्तु प्रकृते अत्र सिद्धान्ते धर्मः स्वतन्त्रः भवति स्वतन्त्रतया कार्यादिकं कर्तुं सः शक्नोति स एव धर्मः चितिः न तु जडः विश्वसिद्धिहेतुः लोकस्य सिद्ध्यर्थं सः धर्मः हेतुः भवति इत्यादि शक्तिसूत्रोक्तस्वरूपं शक्तिसूत्राणि सन्ति तत्र यत् स्वरूपं विद्यते तदेव स्वरूपं धर्मस्य शक्तिसूत्रस्वरूपं ब्रह्मैवेत्युपनिषत्सिद्धान्तः अवगतं वा तादृश धर्मत्वावच्छिन्नं ब्रह्म धर्मित्वावच्छिन्नं ब्रह्म धर्मत्वावच्छिन्नं ब्रह्म इति एवम् इति श्लोकद्वयस्य पिण्डितः निश्चोतितः इत्युक्ते पिழிஞ்சு கொடுத்துட்டேன்னு अर्थं या तद् वळीर्द அந்த श्लोकद्वयस्य रसः तावत् इदानीं स्रवति इत्यर्थः निश्चोतितोऽर्थः इदानीं श्लोकं पश्यतु नित्यं निर्दोषगन्धं निरतिशयसुखं ब्रह्मचैतन्यमेकं धर्मो धर्मीति भेदद्वितयमिति पृथग्भूय मायावशेन धर्मस्तत्वानुभूतिः सकलविषयिणी सर्वकार्यानुकूला शक्तिश्चेच्छादिरूपा भवति गुणगणश्चाश्रयस्त्वेक एव कर्तृत्वं तत्र धर्मी कलयति जगतां पञ्चसृष्ट्यादिकृत्ये धर्मः पुंरूपं कर्तृत्वं तत्र धर्मी कलयति जगतां पञ्चसृष्ट्यादिकृत्ये धर्मः पुंरूपम् आद्या सकल जगदुपादानभावं बिभर्ति अत्र कश्चन विषयः व्याख्यायां न उक्तः धर्मः विद्यते किल धर्मः पुंरूपं यदा आप्नोति तदानीं तदेव स एव धर्मः महाविष्णुः इति उच्यते किल महाविष्णुः एव
सर्वस्यापि जगतः उपादानकारणं भवति। तदनन्तरं स्त्रीरूपा भवति किल शक्तिः, सा एव जगतः निमित्तकारणं भवति। उपादानं तु भगवान् निमित्तं परमेश्वरः इति विद्यते। एवञ्च धर्मः एव पुंरूपम् आपन्नः धर्मः महाविष्णुसंज्ञाम् आपन्नः जगतः किं भवति, उपादानकारणं तत्र पश्यामः। कर्तृत्वं तत्र धर्मी कलयति जगतां पञ्चसृष्ट्यादिकृत्ये धर्मः पुंरूपम् आद्या सकलजगदुपादानभावं बिभर्ति। स्त्रीरूपं प्राप्य दिव्यं भवति च महिषी। यः धर्मः स्त्रीरूपम् आपन्नः किमिति, चण्डी इति, स एव धर्मः किं भावं प्राप्नोति, स्वस्य धर्मिणः पत्नीभावम् आप्नोति। भवति च महिषी स्वाश्रयस्य आदिकर्तुः। स्व आश्रयः धर्मी शिवः, तस्य किं भवति, महिषी भवति, पट्टमहिषी भवति। स्त्रीरूपं प्राप्य दिव्यं भवति च महिषी स्वाश्रयस्यादिकर्तुः। प्रोक्ते धर्मप्रभेदादपि निगमविदां धर्मिवत् ब्रह्मकोटी। अवगतं वा? अस्य व्याख्या अधः न कृता। अस्मदादीनाभिः स्रष्टव्यपदार्थालोचनात्मिका ज्ञानेच्छाकृतिरूपा वृत्तिः घटमहं जानामि इत्यादि। अनन्तरं पश्यामः। श्रीगुरुभ्यो नमः।